अभिवादये नमस्कृतवीक्षित द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी पोलेण्ड् देशस्य सफलयात्रायाः अनन्तरम् अद्य प्राप्नुयात् यूक्रेन् देशम्। राष्ट्रपतिं वोलोदिमीर् जेलेन्स्की इत्येतं मेलिष्यति असौ। संयुक्त राज्य अमेरिका देशस्य यात्रारतः रक्षामन्त्री राजनाथसिंहः अद्य संयुक्त राज्य अमेरिकायाः रक्षामन्त्रिणा लॉयड ऑस्टिन इत्यनेन सह द्विपक्षीयवार्तां कुर्यात्। द्विपक्षीयान् रक्षासम्बन्धान् दृढीकर्तुं तत्र भवेत् चर्चा। कोलकाता नगरे दुष्कर्म हत्या प्रकरणस्य विरोधे 11 दिवसेभ्यः प्रवर्तमानः चिकित्सा सेवा कार्यावरोधः समाप्तः। अद्य प्रभृति सामान्या भवेत् चिकित्सालयेषु ओपीडी इत्येषा सेवा। रोगिणां समस्या भवेत् न्यूना। कोलकाता नगरे च अद्य केन्द्रीयान्वेषणाभिकरणे मेलितुं शक्नुयुः कनीयचिकित्सकानां प्रतिनिधिमण्डलम्। देशः अद्य आचरति प्रथमं राष्ट्रियमन्तरिक्षदिवसम्। तृतीयचन्द्रयानाभियानस्य सफलतायै समर्पितः अस्ति एषः दिवसः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः दिल्ल्यां मुख्यकार्यक्रमे सहभागं कुर्यात्। दिल्ल्यां मद्यनीतिगते प्रवञ्चनाप्रकरणे अरविन्द केजरीवालस्य मुक्तिपरायां याचिकायां शीर्षन्यायालये अद्य भवेत् वादश्रवणम्। केन्द्रीयान्वेषणाभिकरणपरे प्रकरणे मुक्तियाचिकायां भवेत् वादश्रवणम्। सप्तदशवर्षायुर्वर्गीयायां विश्वमल्लप्रतियोगितायां भारतीयमहिलामल्लक्रीडिकानां भद्रतरं प्रदर्शनम्। अदिति कुमारी, नेहा पुलकित, मानसी लाथेर इत्येताः स्वस्वभारवर्गे विजितवत्यः स्वर्णपदकानि। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी पोलेण्ड् यूक्रेन् देशयोः यात्रायाः द्वितीये अन्तिमे च चरणे अद्य कीव् नगरं गच्छेत्। प्रधानमन्त्री मोदी राष्ट्रपतेः वोलोदिमीर् जेलेन्स्की इत्यस्य निमन्त्रणे यूक्रेन् यात्रायाम् अस्ति। प्रधानमन्त्री मोदी अद्य राष्ट्रपतिना जेलेन्स्की इत्यनेन सह सम्मिलेत् अथ उभयोः देशयोः मध्ये द्विपक्षीयसहयोगविषये तत्र चर्चां कुर्यात्। स्वीय पोलेण्ड् देशस्य यात्रावधौ अन्तिमदिवसे प्रधानमन्त्री नरेन्द्र मोदी पोलेण्ड् देशस्य राष्ट्रपतिना आन्द्रेस् डूडा इत्यनेन सह मिलितवान्। पोलेण्ड् यात्रायाः द्वितीयदिवसे प्रधानमन्त्रिणः नरेन्द्र मोदिनः औपचारिकं स्वागतम् आचरितं गतम्। पोलेण्ड् देशस्य प्रधानमन्त्री डोनाल्ड् टस्कः प्रधानमन्त्रिणः मोदिनः स्वागतं विहितवान्। प्रधानमन्त्रिणे मोदिने गार्ड् ऑफ ऑनर इति विशेषसम्माननमपि तत्र प्रदत्तं गतम्। प्रधानमन्त्री नरेन्द्र मोदी वार्सा इत्यत्र स्वीय पोलिश समकक्षेण डोनाल्ड् टस्क इत्यनेन सह द्विपक्षीयोपवेशनं कृतवान्। उभाभ्यां नेतृभ्यां परस्परसहयोगसम्बन्धेषु प्रकरणेषु चर्चा कृता। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अथ तस्य पोलिश समकक्षस्य डोनाल्ड् टस्क इत्यस्य च उपस्थितौ उभयोः देशयोः मध्ये प्रतिनिधिमण्डलस्तरीयः संवादः अभवत्, यस्मिन् महत्त्वपूर्णप्रकरणेषु चर्चा जाता। पोलेण्ड् देशस्य प्रधानमन्त्रिणा सह संयुक्तवार्ताहरसंवादक्रमे प्रधानमन्त्रिणा नरेन्द्र मोदिना उक्तं यत् द्वयोः देशयोः सम्बन्धेभ्यः नूतनदिशं प्रदातुम् अनेके उपक्रमाः चिह्निताः सन्ति। प्रधानमन्त्रिणा उक्तं यत् वयम् इच्छामः यत् पोलिश देशीयसमवायाः भारतस्य मेगा फूड् पार्क्स् इत्यस्मिन् निवेशं कर्तुम् अग्रे आगच्छेयुः। प्रधानमन्त्री नरेन्द्र मोदी तत्रैव उक्तवान् यत् यूक्रेन् पश्चिमैशिया देशेषु संघर्षः अस्माकं सर्वेषां कृते गभीरचिन्तायाः विषयः अस्ति। कस्याः अपि समस्यायाः समाधानं युद्धक्षेत्रे कर्तुं न शक्यते इत्येतस्मिन् भारतस्य दृढविश्वासः अस्ति इति। यूक्रेन और पश्चिम एशिया में चल रहे संघर्ष
हम सभी के लिए गहरी चिंता का विषय है। भारत का यह दृढ़ विश्वास है कि किसी भी समस्या का समाधान रणभूमि में नहीं हो सकता। किसी भी संकट में मासूम लोगों की जान की हानि पूरी मानवता के लिए सबसे बड़ी चुनौती बन गई है। हम शांति और स्थिरता की जल्द से जल्द बहाली के लिए डायलॉग और डिप्लोमेसी का समर्थन करते हैं। अद्य प्रथमतया देशे राष्ट्रियान्तरिक्षदिवसः आचर्यते। अस्य प्रथमान्तरिक्षदिवसस्य विषयः अस्ति चन्द्रमसं संस्पृशन् जीवनं संस्पृशेत् भारतस्य अन्तरिक्षगाथा इति। एतस्मिन् अवसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः नवदिल्लीस्थिते भारतमण्डपम् इत्यत्र मुख्यसमारोहस्य उद्घाटनं कुर्यात्। गतवर्षे एतस्मिन् एव दिवसे चन्द्रयानं तृतीयम् इत्यभियानस्य ऐतिहासिकसफलतायाः अनन्तरमेव एतस्य राष्ट्रियान्तरिक्षदिवसाचरणस्य आरम्भः जातः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः राष्ट्रपतिभवनस्थिते गणतन्त्रमण्डपे एतस्य वर्षस्य राष्ट्रियविज्ञानपुरस्कारान् प्रदत्तवती। एते पुरस्काराः 4 वर्गेषु प्रदत्ताः, येषु विज्ञानरत्नपुरस्कारः, विज्ञानश्रीः पुरस्कारः, विज्ञानयुवपुरस्कारः, विज्ञानदलपुरस्कारः च सन्ति। विज्ञानरत्नवर्गे एकः पुरस्कारः, विज्ञानश्रीः इत्यस्मिन् वर्गे 13, विज्ञानयुववर्गे 18, विज्ञानदलवर्गे एकः पुरस्कारः च उपायनीकृतः। रक्षामन्त्री राजनाथसिंहः संयुक्तराज्यामेरिकादेशस्य 4 दिवसीययात्रायै ह्यः वाशिङ्ग्टन् नगरं प्राप्तवान्। अद्य सः संयुक्तराज्यामेरिकादेशस्य रक्षामन्त्रिणा लॉयड ऑस्टिन् इत्येतेन सह द्विपक्षीयमेलनं कुर्यात्। उभौ नेतारौ परस्परं रक्षासहयोगं दृढीकर्तुं चर्चां करिष्यतः। एतदतिरिक्तं सः राष्ट्रियसुरक्षापरामर्शकेण जैक सुलिवन् इत्यनेन सह अपि सम्मिलेत्। रक्षामन्त्रिणः तत्र भारतीयसमुदायेन सह संवादस्य अपि कार्यक्रमः स्थापितः अस्ति। कोलकातानगरस्थितस्य आर्जिकर इत्याख्यस्य चिकित्सामहाविद्यालयस्य प्रशिक्षणपरायाः चिकित्सिकायाः दुष्कर्महत्यापरे प्रकरणे उच्चतमन्यायालयीये वादश्रवणे जाते सति एम्स इत्यस्य आवासीयचिकित्सकाः चिकित्सासेवाकार्यावरोधं समाप्तवन्तः। वस्तुतः उच्चतमन्यायालयस्य आश्वासनानन्तरं दिल्ल्याः एम्स इत्यस्य चिकित्सालयस्य रेजिडेंट डॉक्टर एसोसिएशन इत्येतया संस्थया 11 दिवसीयः चिकित्सासेवाकार्यावरोधः समाप्तः अस्ति। ध्यातव्यमेतत् यत् कोलकातानगरस्य आर्जिकर इत्याख्ये चिकित्सालये ऑगस्ट मासस्य 9 दिनाङ्के प्रशिक्षणपरां चिकित्सिकाम् आलक्ष्य जाते क्रूरता प्रकरणे 11 दिवसान् यावत् विरोधं कुर्वन्तः समयेऽपि चिकित्सकाः सामान्यचिकित्सासेवाकार्यार्थं पुनः प्रत्यावर्तिताः भवेयुः इति उच्चतमन्यायालयस्य विनिर्देशम् अवाप्य कार्यावरोधं तत्र समग्रं समाप्तवन्तः। त्रयाणां संस्कृतविश्वविद्यालयानां संयुक्ततत्त्वावधाने 2 दिनात्मकः उत्कर्षमहोत्सवः आचर्यमाणः अस्ति। AICTE इत्यस्य परिसरे आयोज्यमानस्य एतस्य उत्कर्षमहोत्सवस्य समायोजनमालक्ष्य तत्र किं जातं तस्य लक्ष्यं किमस्ति इति अस्मदीयसहयोगिना डॉक्टर नारायणदत्तमिश्रेण सह संवादक्रमे निरूपितवान् श्री लालबहादुरशास्त्री राष्ट्रियसंस्कृतविश्वविद्यालयस्य कुलपतिः प्रोफेसर मुरलीमनोहरपाठकः। उत्कर्षमहोत्सवः साम्प्रतम् आयोज्यमानः अस्ति, यत्र वस्तुतः केन्द्रीयसंस्कृतविश्वविद्यालयत्रयस्य वस्तुतः अत्र सम्पृक्तिः अस्ति। साम्प्रतं LBS इति नाम्ना पूर्वत्र वस्तुतः ज्ञातः विश्वविद्यालयः, प्रसिद्धः विश्वविद्यालयः इदानीं राष्ट्रियसंस्कृतविश्वविद्यालय नाम्ना ख्यातः अस्ति। तस्य कुलपतिवर्यः प्रोफेसर मुरलीमनोहरपाठकवर्यः अस्मत्समक्षं राजते। महोदय, उत्कर्ष नाम्ना यः महोत्सवविशेषः आयोज्यमानः अस्ति, अहं ज्ञातुकामः यत् किं वस्तुतः एतस्य उद्देश्यं? कस्य उत्कर्षः? अत्र संस्कृतस्य उत्कर्षः, संस्कृतविश्वविद्यालयस्य उत्कर्षः, संस्कृतज्ञानाम् उत्कर्षः।
मन्ये यदि केवलं संस्कृतस्यैव उत्कर्षः भवेत् तर्हि संस्कृतज्ञानामपि उत्कर्षः भविष्यत्येव, संस्कृतविश्वविद्यालयानामपि उत्कर्षः भविष्यत्येव। इदानीं विश्वस्मिन् विश्वे बह्व्यः समस्याः सन्ति, तासां सर्वासां समस्यानां समाधानं संस्कृते अस्ति इति सर्वे जानन्ति, किन्तु तासां समस्यानां समाधानार्थम् अस्माभिः मिलित्वा किं कर्तव्यम् इति विचारः प्रथमतया कार्यक्रमाय अमुष्मयी अस्माकं मनसि आगतः। अतः संस्कृतस्य कानि कानि क्षेत्राणि सन्ति, कस्मिन् क्षेत्रे वयं मिलित्वा कार्यं कर्तुं शक्नुमः। अतः इदानीं विकसित भारतस्य स्वप्नः अस्माकं प्रधानमन्त्रिणा दृष्टः, सः स्वप्नः कथम् अस्माभिः पूरयितुं शक्यते। अतः भारतीय ज्ञान परंपरा का अस्ति, विकसित भारतस्य कृते संस्कृतस्य किं योगदानं भवितुमर्हति इति सर्वान् विषयान् समासाद्य एकत्रीकृत्य अस्माभिः दिनद्वयव्यापिन्याम् अस्यां संगोष्ठिन्यां चर्चा चलन्ती आस्ते। मन्येऽहं यत् चर्चानन्तरं संगोष्ठ्यनन्तरं केचन उपायाः अपि अस्माकं समक्षम् आगन्तुं शक्नुवन्ति, यान् उपायान् संश्रित्य संस्कृतस्य विकासः, संस्कृतज्ञानां विकासः, संस्कृतविश्वविद्यालयानां विकासः, तन्मुखेन समग्रस्यापि देशस्य विकासः भवितुम् अर्हति इत्येव अस्माकीना कामना अस्ति, इत्येव अस्माकं मुख्यम् उद्देश्यम् अस्ति। धन्यवादः। मन्ये महोदयेन यद्यदुक्तम् उद्देश्यमात्रं तदेव अत्र सफलीभूतं स्यात्। अहं तावत् दृश्यांकनकारेण भीमसिंहेन सह नारायणदत्तमिश्रः, DD न्यूज़। कोलकाता नगरस्थस्य आर्जिकर इत्याख्य चिकित्सा महाविद्यालयस्य प्रशिक्षुचिकित्सिकायाः दुष्कर्महत्यापरिप्रकरणे सकले अपि देशे चिकित्सकाः न्यायस्य याचनां कुर्वन्तः आलक्ष्यन्ते। कोलकाता नगरे तावत् भाजपा दलीयाः नेतारः कार्यकर्तारः च एतस्य कुकृत्यस्य प्रबलं विरोधप्रदर्शनं विहितवन्तः। पश्चिमबंगाल विधानसभायां विपक्षनेता सुवेन्दु अधिकारी इत्यसौ उक्तवान् यत् भाजपा इत्येतत् हि दलं न्यायार्थं युद्धं करोति, न्यायः तु दातव्यः एव। अथ ममता बनर्जी इत्यसौ तावत् मुख्यमन्त्रिपदात् त्यागपत्रं प्रयच्छेत् इति। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। वार्तान्त्ये तावत् पश्यामः। राष्ट्रियान्तरिक्षदिवसावसरे अद्य एतत् संस्कृतं प्रतिवेदनम्। धरातलतः ऊर्ध्वम् ऊर्ध्वतरं हि यत् यत् भवति स्थानं तदेव साधारणतः उच्यते अन्तरिक्षम् इति। पृथिव्यपेक्षया अत्रैव ग्रहाणाम् उपग्रहाणां क्षुद्रग्रहादीनां सारतः सूर्यचन्द्रतारकादीनां स्थितिः या सा एव प्राचीनकालिकम् अथ आधुनिकम् उन्नतोन्नीयमानं विज्ञानमपि चमत्कुर्वती आकर्षन्ति च आह्वयते इति प्रतिभाति। अथ अपि प्राचीन भारतीय शास्त्राणि उत्तरन्ति वा अन्तरिक्षान्वेषणसम्बद्धान् प्रश्नान् इति उद्भवेदेव चेत् जिज्ञासा बहुषु आधुनिकजनमनस्सु तर्हि वेदाङ्गशास्त्रसङ्कुलमेव अत्र जिज्ञासोपशमनाय पर्याप्तम्। वस्तुतः कस्मै अस्ति अधुना प्रच्छन्नं प्राचीनशास्त्रकाराणाम् अद्भुतं खगोलविज्ञानवैभवम्। हमारे यहाँ सदियों पहले अनुसंधान परंपरा के आर्यभट्ट, ब्रह्मगुप्त, वराहमिहिर और भास्कराचार्य जैसे ऋषि मनीषी हुए थे। सूर्य सिद्धांत जैसे ग्रंथों में भी कहा गया है, सर्वत्रैव मही गोले, सर्वत्रैव मही गोले स्वस्थानम उपरि स्थितम मन्यन्ते खेयतो गोलस तस्य क्व ऊर्ध्वं क्व वादः।
वस्तुतः खगोलविज्ञानतत्त्वानि गणनापरे ज्योतिषशास्त्रे तु प्राचीनवैज्ञानिकैः शास्त्रीयग्रन्थेषु बहुपूर्वमेव बहुधा निरूपितानि। आप्राचीनकालतः गणितखगोलविज्ञानयोः एतत् हिमञ्जुलसन्निवेशनं नूनम् आधुनिकान् अपि वैज्ञानिकान् चमत्करोति, आकर्षति, साकल्येन अन्तरिक्षस्थं रहस्यजातम् इतोपि अन्वेष्टुं प्रेरयति एव। The very first book which I come across in Sanskrit, which talks about the domain which I am familiar with, is the Surya Siddhanta. Many of you would have known about this book. And this is the book specifically talks about the solar system, the sun, the planets, and how the planets move around the sun, the periodicity of this movement, the time scales which are involved, the size of this, the whole structure, even the size of the earth. Even to think that your earth is a sphere, it has a diameter, it has a circumference. I think all these thoughts that happened there that time, it didn't stay here. It traveled all the way through the Arabic travelers. It went to Europe, and thousands of years later, the knowledge came back to us in the form of discovery by the great scientists of the Western world. Though it was all found out here, it was written down in this language. अवश्यम् आधुनिकाः भारतीयाः वैज्ञानिकाः भारतीयान्तरिक्षानुसन्धानसङ्घटनेन सम्बध्य अन्तरिक्षगतां स्वकीर्तिम् इतोपि संवर्धयन्तः सन्ति।